प्रधानमंत्री नरेंद्र मोदी रूसस्य राष्ट्रपति व्लादिमीर पुतिनश्च एकविंशतितमे भारत-रूस वार्षिक शिखर सम्मेलने भागं गृहीतवन्तौ। उभाभ्यां देशाभ्याम् अन्तरा व्यापारोर्जा, संस्कृति, बौद्धिक संपदा, जनशक्ति इत्यादि नैकेषु क्षेत्रेषु सहमति संजाता। प्रधानमंत्री नरेंद्र मोदी अद्य गोरखपुरे प्रायः 96 कोटि रूप्यकाणां विकासयोजनाः राष्ट्राय समर्पयिष्यति। सः कृषकेभ्यः अतितराम् उपयोगिनः उर्वरक संयन्त्रस्यापि उद्घाटनं विधास्यति। मोदी तत्र अखिल भारतीय आयुर्विज्ञान संस्थानमपि सः राष्ट्राय समर्पयिष्यति। लोकसभायां नेशनल इंस्टीट्यूट ऑफ फार्मास्यूटिकल एजुकेशन एंड रिसर्च विधेयक 21-20 पारितम्। निम्न सदने अद्य उच्च न्यायालयस्य सर्वोच्च न्यायालयस्य च न्यायाधीशानां वेतन सेवा संशोधन विधेयकं, राज्यसभायां च ART विनियमन विधेयकं, सरोगेसी रेगुलेशन विधेयकं च प्रस्तोष्यन्ते। देशे अधुनावधि प्रायः 1,28 कोटिः 66 लक्षं च जनाः कोविड रोधी सूच्यौषधं प्राप्तवन्तः। जनसंख्यायाः 85% अधिकाः जनाः सूच्यौषधस्य प्रथमां मात्रां प्राप्तवन्तः। अपरतः महाराष्ट्रे ओमिक्रॉन संक्रमितानां संख्या वर्धित्वा 10 जाता। कोरोना सूच्यौषधम् अभिलक्ष्य चर्चायै WHO इत्येतस्य विशेषज्ञ समूहस्य अद्य उपवेशनं भविष्यति। इटली देशेन नवाः कोविड प्रतिबन्धाः ख्यापिताः। ये पूर्णां सूच्यौषधं न प्राप्तवन्तः तेभ्यः सार्वजनिकेषु स्थलेषु प्रवेशाय अनुमतिः न भविष्यति। अपि च अमेरिका राष्ट्रपति जो बाइडेन, रूसी राष्ट्रपति व्लादिमीर पुतिन इत्येतौ अन्तरा अन्तर्जालमाध्यमेन उपवेशने अमेरिका विदेशमन्त्री एंटनी ब्लिंकेन इत्यसौ यूक्रेनस्थ राष्ट्रपति व्लादिमीर जेलेन्स्की इत्यनेन आलापं कृतवान्। ब्लिंकेन यूक्रेन देशे रूसस्य आक्रमणस्य सम्भावनासु रूसाय गंभीरार्थिक परिणाम सन्दर्भे प्राह। अभिवन्दनम्, अयं जनः अस्ति तेजप्रकाशः। अत्र भवतां स्वागतम् एतस्मिन् डीडी न्यूज वार्ता प्रसारणे। अथेदानीं वार्ताः विशदय। नवंबर 19-2000 वर्षान्ते एतत् प्रथमवारमस्ति यदा प्रधानमंत्री नरेंद्र मोदी रूसस्य राष्ट्रपतिः व्लादिमीर पुतिनश्च सोमवासरे राजधान्यां नवदेहल्यां 21तमे वार्षिक शिखर सम्मेलने सम्मिलितौ अभवताम्। एतस्मिन् अवसरे प्रधानमंत्री उक्तवान् यत् कोविड संक्रमणान्ते अपि रूसेन सह भारतस्य विशिष्टा रणनैतिकी सहमति सुदृढा स्थिता। उभाभ्यां देशाभ्यां महामारी काले सूचिका भेदनस्य परीक्षणानि, उत्पादनानि अथ च नागरिकान् तद्देशेभ्यः प्रेषणे सहायता विहिता। प्रधानमंत्री मोदी देशयोः सम्बन्धानां प्रगाढतायै राष्ट्रपतिः पुतिनस्य विशेषरूपेण आभारं व्यक्तीकृतवान्। तत्रैव रूसस्य राष्ट्रपतिः व्लादिमीर पुतिनश्च भारतस्य यात्रायां प्रसन्नताम् अव्यक्तीकृतवान्। अमुना देशौ अन्तरा वर्तमान वर्षे व्यापारे 38% वृद्धौ सन्तोषं प्रकटयता निवेशाय आशा संदर्शिता। ह्यः भारत रूस देशौ अन्तरा प्रथमं 2+2 इत्येतद् मन्त्रिस्तरीय शिखर सम्मेलनं नवदेहल्यां सम्पन्नम्, यत्रोभयोः देशयोः प्रतिनिधित्वं रक्षामन्त्रिभ्यां विदेशमन्त्रिभ्यां च वार्ताप्रक्रमे कृतम्। डॉक्टर जयशंकरः उपवेशनान्ते स्वप्रारम्भिक टिप्पण्यां कथितवान् यद् अमी वैश्विक भूराजनैतिक वातावरण एकस्मिन् महत्त्वाधायिने निष्कर्षे उपवेशनं कृतवन्तः। वयं निकटतम मित्रत्वेन अथ च रणनैतिक सहमतित्वेन भारत रूसयोः पारस्परिकहितरक्षणाय जनशान्तिं, प्रगतिं, समृद्धिं च सुनिश्चेतुं सम्मिल्य कार्यं कुर्मः। देशाभ्यां राजनैतिक स्तरे सक्रियो विचारविमर्शो सञ्जातः। तत्रैव राजनाथ सिंह उक्तवान् यदिदं दिनं द्विपक्षीय सम्बन्धेभ्यः ऐतिहासिको वर्तते। समुपवेशनान्ते 4 सहमतिपत्रेषु हस्ताक्षराण्यपि अभवन्, येषु 6 लक्षाधिकानि AK-203 असॉल्ट राइफल इत्यभिधानि शस्त्राणि क्रयणाय अनुबन्धः सञ्जातः।
अथ चैक-30-उत्तर-2000 यावत् सैन्य-तकनीकी-सहयोगः कार्यक्रमे सहमतिपत्राणि सम्मिलितानि सन्ति। एतस्मादेव प्राक् विदेशमन्त्री डॉक्टर जयशंकरः रूसस्य विदेशमन्त्री सर्गेई लावरोव इत्यमुना सह समुपवेशनं कृतवान्। तेनोक्तं यत् भारत-रूसयोः प्रतिभागित्वं विशिष्टम् अद्वितीयं चास्ति। रक्षामंत्री राजनाथ सिंह रूसस्य रक्षामंत्री सर्गेई शोइगु सैन्ये तत्सैन्य सहयोगे च भारत-रूसयोः प्राशासनिकस्य आयोगस्य 20तमे उपवेशने भागं गृहीतवन्तौ। राजनाथ सिंह भारताय रूसस्य सुदृढं समर्थनं शंसितवान्। The pandemic, the extraordinary militarization and expansion of armament in our neighborhood, and the unprovoked aggression on our northern border since early summer of 2020 have thrown in several challenges. India is confident of overcoming these challenges with its strong political will and inherent capability of its people. India seeks partners who are sensitive and responsive to India's expectations and requirements. Excellencies, I am glad that despite all these challenges, India-Russia defense engagements progressed in an unprecedented manner in recent times. रूसस्य राष्ट्रपतेः व्लादिमीर पुतिनस्य भारतयात्रामुद्दिश्य विदेशसचिवः हर्षवर्धनः श्रृङ्गला अवदत् यत्र अत्रावधौ उभयोर्देशयोर्मध्ये 28 सहमतयः सञ्जातानि सन्ति। अत्र सहमतिषु व्यापारोर्जा, संस्कृति, जनशक्ति, बौद्धिक सम्पदादि सम्बद्धाः विषयाः अन्यतमाः सन्ति। A record number of 28 agreements or MOUs were concluded during this visit. These agreements were both government to government as well as business to business, including involving our public sector units in both countries. The agreements cover a very wide range of sectors, including trade, energy, culture, intellectual property, accountancy, cyber attacks in the banking sector, manpower, geological exploration, survey, education, etc. India and Russia have also signed a program of cooperation in the field of defense for the next 10 years, 2021 to 2031. The diversity of agreements and MOUs signed today shows the multifaceted nature of our bilateral partnership. प्रधानमंत्री नरेंद्र मोदी अद्य उत्तरप्रदेशे गोरखपुरं गमिष्यति। तत्र असौ अनेकसहस्रकोटिरूप्यकाणां विकासयोजनाः प्रदेशाय समर्पयिष्यति। श्रीमोदी गोरखपुरे कृषकेभ्यः अतितराम् उपयोगिनः उर्वरकसंयन्त्रस्य आरम्भं करिष्यति। अपरतः स्वास्थ्यक्षेत्रे एम्स इत्येतत् अखिल भारतीयायुर्विज्ञानसंस्थानमपि सः राष्ट्राय अर्पयिष्यति। प्राय 1,000,कोटिरूप्यकात्मकस्य एतस्य परिसरस्य आधारशिला प्रधानमन्त्रिणा 16अधिक-2000तमे वर्षे स्थापिता आसीत्। एतदतिरिच्य सः क्षेत्रीयचिकित्सानुसन्धानकेन्द्रस्य नूतनस्य भवनस्य अपि समुद्घाटनं करिष्यति। पूर्वाञ्चलक्षेत्रे तिसृणां बृहत्स्तरीयाणां विकासपरियोजनानाम् आरम्भात् पूर्वीये उत्तरप्रदेशे समग्रविकासः भविष्यति इति आकल्प्यते। नागालैण्डस्य घटनान्तरं ह्यः संसदः उभयोः सदनयोः गृहमन्त्री अमितशाह उक्तवान् विज्ञापितवान् च यत् इयं पूर्णा घटना असत्यपरिज्ञानकारणात् अभवत्। भारतप्रशासनं शोकं व्यक्तीकरोति। एतद्घटनान्ते सेनया उच्चस्तरीयं निरीक्षणं प्रारब्धम् अथ च राज्यप्रशासनेन SIT इत्येतस्य संघटनम् अपि विहितम्। मामले की गंभीरता को ध्यान में रखते हुए इस मामले को राज्य अपराध पुलिस स्टेशन को जांच के लिए सौंप दिया गया है। इस संदर्भ में एक विशेष जांच टीम SIT का गठन किया गया है, जिसे 1 माह के अंदर जांच पूरी करने के निर्देश दिए गए हैं। प्रभावित क्षेत्र में किसी और अप्रिय घटना को रोकने के लिए अतिरिक्त बलों की तैनाती कर दी गई है। सेना की 3 कोर मुख्यालय द्वारा एक प्रेस वक्तव्य जारी किया गया है, जिसमें निर्दोष नागरिकों की दुखद मृत्यु के घटनाक्रम पर अत्यधिक दुख सेना द्वारा व्यक्त किया गया है।
सेना द्वारा इन दुर्भाग्यपूर्ण मृत्यु के कारणों की जांच उच्चतम स्तर पर की जा रही है और कानून के अनुसार समुचित कार्यवाही की जाएगी। गृहमंत्री उक्तवान् यद् मासाभ्यन्तर एव निरीक्षणं कारयित्वा दोषिणो दण्डभाजो भविष्यन्ति। भविष्ये ईदृशी अन्यापि कापि घटना न संभवेत इत्येतदर्थम् अपि आवश्यकाः दिङ्निर्देशाः प्रदत्ताः सन्ति। घटना की सूचना मिलने पर मैंने तत्काल नागालैंड के गवर्नर और मुख्यमंत्री जी से संपर्क किया। गृह मंत्रालय द्वारा भी नागालैंड के मुख्य सचिव और पुलिस महानिदेशक से संपर्क किया गया। कल पूरे दिन स्थिति को मॉनिटर किया गया। गृह मंत्रालय द्वारा तुरंत पूर्वोत्तर के प्रभारी अपर सचिव को कोहिमा भेजा गया, जहां उन्होंने आज सुबह नागालैंड राज्य सरकार के मुख्य सचिव एवं अन्य वरिष्ठ अधिकारियों और अर्धसैनिक बलों के वरिष्ठ अधिकारियों के साथ बैठक की, स्थिति का विस्तारपूर्ण समीक्षा की है, ताकि यह सुनिश्चित किया जा सके कि शीघ्र सामान्य स्थिति बहाल हो। लोकसभायां नेशनल इंस्टीट्यूट ऑफ फार्मास्यूटिकल एजुकेशन एंड रिसर्च विधेयकम् 21-20 पारितं। निम्नसदने अद्य उच्चन्यायालयस्य सर्वोच्चन्यायालयस्य च न्यायाधीशानां वेतन सेवा संशोधन विधेयकं, राज्यसभायां च ART विनियमन विधेयकं, सरोगेसी रेगुलेशन विधेयकं च प्रस्तोष्यन्ति। विगत सप्ताहवत् संसदि सोमवासरे अपि कोलाहलः एव सञ्जातः। प्रश्नकालस्य प्रश्नोत्तराणि अतिरिच्य कानिचित् विधातव्यानि कृत्यजातानि अपि द्रष्टुं प्राप्तानि। एतन्मध्ये एव विपक्षः उभयोः सदनयोः नागालैंड घटना प्रसंगाय गृहमन्त्रिणो वक्तव्यं याचितवान्। राज्यसभायां सभापति एम वेंकैया नायडू, लोकसभायां च ओम बिड़लाः गृहमन्त्रिणः सदनयोः गृहमन्त्री वक्तव्यस्य च सूचनां दत्तवन्तौ। राज्यसभायां गृहमन्त्रिणो वक्तव्यकाले अपि विपक्षस्य कोलाहलः स्थितः। पूर्वं महार्हता चर्चा प्रसंगम् इच्छन् विपक्षः न तद्विषयं पुनरपि चर्चितवान्। सततकोलाहलकारणात् राज्यसभायाः कार्यवाहिता आमङ्गलवासरं स्थगिता। तत्रैव लोकसभायां प्रश्नकालकाले प्रमुखविषयेषु चर्चा सञ्जाता। एकस्य प्रश्नस्य उत्तरे जनजातीय कार्यमन्त्री अर्जुन मुंडा सदनं विज्ञापितवान् यत् 70-30 अनुच्छेदस्य वारणान्ते अपि अधुना जम्मूकश्मीरे जनजातिकल्याणाय योजनाः निर्बाधतया प्रवर्तिष्यन्ति। देशे अधुनावधि प्रायः एकमर्बुदम् 28 कोटिः 66 लक्षं च जनाः कोविड रोधि सूच्यौषधं प्राप्तवन्तः। जनसंख्यायाः 85% जनाः सूच्यौषधस्य प्रथमां मात्रां प्राप्तवन्तः। अत्रान्तरे महाराष्ट्रे ओमिक्रॉन संक्रांतानां संख्या संवर्ध्य 10 सञ्जाता। गतदिने 2 प्रकरणे समक्षम् आगति। कोरोना सूच्यौषधमभिलक्ष्य चर्चायै WHO इत्येतस्य विश्वस्वास्थ्यसङ्घटनस्य विशेषज्ञसमूहस्य च अद्य उपवेशनं भविष्यति। तत्रान्तरे इटलीदेशेन नवाः कोविड प्रतिबन्धाः ख्यापिताः सन्ति। अत्र ध्यानास्पदमस्ति यद् ये पूर्णं सूच्यौषधं न प्राप्तवन्तः तेभ्यः सार्वजनिकेषु स्थलेषु प्रवेशाय अनुमतिः न भविष्यति। अमेरिकीय राष्ट्रपति जो बाइडेन रूसी राष्ट्रपति व्लादिमीर पुतिन इत्येतौ अन्तरा अन्तर्जालमाध्यमेन उपवेशने अमेरिक विदेशमन्त्री एंटनी ब्लिंकेन इत्यसौ यूक्रेनस्थ राष्ट्रपति वोलोडिमिर जेलेंस्की इत्यनेन आलापं कृतवान्। ब्लिंकेन यूक्रेन देशे रूसस्य आक्रमणस्य सम्भावनासु रूसाय गंभीरार्थिक परिणाम सन्दर्भे अपि प्राह। एतद्वार्ता संस्करणम् अधुना सम्पद्यते। अभिनवाभिर्वार्ताभिः सह पुनः उपस्थास्यामः। भूयात् तावत् शुभं मङ्गलम्।